श्रीमन्नारायणीयं दशकं तत्त्वज्ञानोत्पत्ति शुद्धा निष्कामधर्मैः प्रवरगुरुगिरात्स्वरूपं परं ते शुद्धं देहेन्द्रियादिव्यपगतमखिलं व्याप्तमावेदयन्ते नानात्वसौल्यकार्श्यादि तु गुणजवपुस्सङ्गतोध्यासितं ते वह्ने दारुप्रभेदेष्विव महादनुता दीप्तता शान्ततादि दी। आचार्याख्याधरस्तारणि समनुमिलच्छिष्यरूपोत्तरारण्या वेधोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्मालीवासनातत्कृतनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्याशिखिनि च विरते त्वन्मयी खल्ववस्ता। एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल नैकां तात्यन्तिकास्ते कृषिवदगदषाड्गुण्यषट्कर्मयोगाः धुर्वैकल्यैरकल्या अपि निगमपथास्तत्फला मत्तास्त्वं विस्मरन्तः प्रसजति पतनी यां त्यनन्तान् विषादान् त्वल्लोका धन्यलोकः क्वनुभयरहितो यत् पदार्थद्वयां ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभां एवं भावे त्वधर्मार्जिता बहुतमसां का कथा नारकाणां त्वन्मे त्वं चिन्धिबन्धं वरदकृपणबन्धो कृपापूरसिन्धो यताध्यात्तन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया तव तु विरचितौ स्वप्नबोधोपमौतौ भद्ये जीवद्विमुक्तिम् गतिदा तवतीको भुंते देहद्रुमस्त विषयफलसापरो जीवन जीवन्मुम विधमी वचसा किं दूर दूरदूरे तन्नामाशुद्धबुद्धेन च लघु मनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृशिष्टास्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यामंशु किञ्चिद् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपिह प्रयतितमनसस्त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चित् च रूपं तव न निगदितं तां न वाचं भ्रियासं यो यावान्यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावस्वधनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां दर्शनस्पर्शनादिः भूयन्मे त्वत्प्रपूजां नतिनुतिगुणकर्मानुकीर्त्यादरूपी यद्यल्लभ्येत तत्तत्तव समुपहृतं देवदासोऽस्मितेऽहं त्वद्घेहोन्मार्जनाद्यं भवतु मम मुहुः कर्मनिर्मायमेव सूर्याग्निब्रह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमाद्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोमाव्रतनियमतपःसाङ्ख्ययोगैर्धुरापम् त्वस्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रं भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव हरगदान् कृष्णवातालयेश तत्त्वज्ञानोत्पत्ति अनु तम्बदनाल्गव दशकं समाप्तं नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द